द्वादश आर्यस्तुति। उद्यन्नद्य विवस्वानारोहन्नुत्तरां दिवं देवः यद्रोग्रं मम सूर्यो हरिमानं चाशु नाशयतु। निमिषार्धेनैकेन द्वे च शते द्वे सहस्रे द्वे क्रममानयोजनानां नमोऽस्तु ते नलिननाथाय। कर्मज्ञानकदशकं मनश्च जीव इति विश्वसर्गाय। द्वादशदा यो विचरति सा द्वादश मूर्तिरस्तु मोदाय। त्वं हि यजुर्रुक्सामः त्वमागमस्त्वं वष्टकारः त्वं विश्वं त्वं हंसः त्वं बाणो परमहंस शिवरूपाज्ञानमहं त्वक्त्यो मुक्तिं जनार्दनाकारात्। शिखिरूपादैश्चर्यं त्वत्तश्चारोग्यमिच्छामि। त्वचिदोषा दृशिर्दोषाः ह्यदि दोषा ये किलेन्द्रियजदोषाः तान् पूषा हतदोषः किञ्चिद्रोषाग्निना दहतु। धर्मार्थकाममोक्षप्रतिरोधानुग्रता पवेगकरान् बन्दीकृतेन्द्रियगणान् गदान् विखण्डयतु चण्डाशुः। येन विनेदं तिमिरं जगदेत्यग्रसति चरमचरमखिलं द्रुतबोधं तं नलिनी भर्तारं हर्तारमा पदामीडे। यस्य सहस्रभीषोरभीषु लेशो हिमांशु बिम्बगतः भासयति नक्तमखिलं भेदयतु विपद्गणानऋणुः। तिमिरमिव नेत्रतिमिरं पटलमिवाशेषरोगपटलं नः काशमिवादिनिकायं कालपिता रोगयुक्ततां हरतात्। वाताश्मरीगदार्श्यस्व दोषमहोदरप्रमेहांश्च ग्रहणीभङ्गधराख्या महतीस्त्वं मे रुजोहंसि। त्वं माता त्वं शरणं त्वं दाता त्वं धनं त्वम् आचार्यः त्वं त्राता त्वं हर्ता विपदार्मकप्रसीद मम भानो। इत्याद्याद्वादशकं साम्बस्य पुरो नभस्थलात् पतितं पठतां भाग्यसमृद्धिः समस्तरोगक्षयश्च स्यात् इति श्री साम्बकृत द्वादशाया सूर्यस्तुतिः।